अथैकोनाशीतितमोऽध्यायः श्रीशुक उवाच ततः पर्वण्युपावृत्ते प्रचण्डः पांसुवर्षणः भीमो वायुरबुद्राजन् पूयगन्धस्तु सर्वशः ततो मेध्यमयं वर्षं बल्वलेन विनिर्मितम् अभवद्यज्ञशालायां सोऽन्वदृश्यत शूलदृक् तं विलोक्य बृहत्कायं भिन्नाञ्जनचयोपमं तप्तताम्रशिखाश्मश्रुं दंष्ट्रोग्रभ्रुकुटीमुखं सस्मारमुसलं रामः परसैन्यविदारणं हलं च दैत्यदमनं तेतूर्णमुपतस्ततुः तमाकृष्य हलाग्रेण बल्वलं गगनेचरं मुसलेनाहनत्क्रुद्धो मूर्ध्नि ब्रह्मद्रुहं बलः सोपतद्भुवि निर्मिन्न ललाटो सृक्समुत्सृजन् मुञ्चन्नार्तस्वरं शैलो यथा वज्रहतोरुणः संस्तुत्य मुनयो रामं प्रयुज्या वितताशिषः अभ्यषिञ्चन्महाभागा वृत्रघ्नं विबुधा यथा वैजयन्तीं ददुर्मालां श्रीदामाम्लानपङ्कजां रामाय वाससी दिव्ये दिव्यान्याभरणानि च अत तैरभ्यनुज्ञातः कौशिकीमेत्य ब्राह्मणैः स्नात्वा सरोवरमगात् यतः सरयुरस्रवत् अनुस्रोतेन सरयुं प्रयागमुपगम्य सः स्नात्वा सन्तर्प्य देवादीं जगाम पुलहश्रमं गोमतीं कण्टकीं स्नात्वा विपाशां शोण आप्लुतः गयां गत्वा पितृनिष्ट्वा गङ्गासागरसङ्गमे उपस्पृश्य महेन्द्राद्रौ रामं दृष्ट्वाभिवाद्य च सप्तगोदावरीं वेणां पम्पां भीमरतीं ततः स्कन्दं दृष्ट्वा ययौ रामः श्रीशैलं गिरिशालयं द्रविडेषु महापुण्यं दृष्ट्वाद्रिं वेङ्कटं प्रभुः कामकोष्णीं पुरीं काञ्चीं कावेरीं च सरिद्वरां श्रीरङ्गाख्यं महापुण्यं यत्र सन्निहितो हरिः ऋषभाद्रिं हरेः क्षेत्रं दक्षिणां मथुरां तथा सामुद्रं सेतुमगमत् महापातकनाशनं तत्रायुतमदाद्धेनोः ब्राह्मणेभ्यो हलायुधः कृतमालां ताम्रपर्णीं मलयं च कुलाचलं तत्रागस्त्यं समासीनं नमस्कृत्याभिवद्य च योजितस्तेन चाशीर्भिः अनुज्ञातो गतोर्णवम् दक्षिणं तत्र कन्याख्यां दुर्गां देवीं ददर्श सः ततः फाल्गुनमासाद्य पञ्चाप्सरसमुत्तमं विष्णुः सन्निहितो यत्र स्नात्वा स्पर्शद्गवायुतं ततोऽभिव्रज भगवान् केरलां स्तुत्रिगर्तकान् गोकर्णाख्यं शिवक्षेत्रं सान्निध्यं यत्र दुर्जटेः आर्यां द्वैपायनीं दृष्ट्वा शूर्पारकमगद्बलः तापीं पयोष्णीं निर्विन्द्यामुपस्पृश्यात दण्डकं प्रविश्य रेवामगमत् यत्र माहिष्मतीपुरी मनुतीर्थमुपस्पृश्य प्रभासं पुनरागमत् श्रुत्वा द्विजैः कथ्यमानं कुरु पाण्डवसंयुगे सर्वराजन्यनिधनं भारं येने हृतं भुवः स भीमदुर्योधनयोः गदाभ्यां युध्यतोर्मृदे वारयिष्यन् विनशनं जगामयदुनन्दनः युधिष्ठिरस्तु तं दृष्ट्वा यमो कृष्णार्जुनावपि अभिवाद्याभवं स्तूष्णीं किं विवक्षुरिहागतः गदापाणी उभौ दृष्ट्वा संरब्धौ विजयैषिणौ मण्डलानि विचित्राणि चरन्ताविदमब्रवीत् युवां तुल्यबलौ वीरो हे राजन् हे वृकोदर एकं प्राणादिकं मन्ये उतैकं शिक्षयादिकं तस्मादेकतरस्येक युवयोः समवीर्ययोः न लक्ष्यते जयोऽन्यो वा विरमत्वपलोरणः न तद्वाक्यं जगृहतुः बद्धवैरौ नृपार्थवत् अनुस्मरन्तावन्योन्यं दुरुक्तं दुष्कृतानि च दिष्टं तदनुमन्वानो रामो द्वारवतीं ययो उग्रसेनादिभिः प्रीतैः ज्ञातिभिः समुपागतः तं पुनर्नैमिषं प्राप्तं ऋषयो याजयन्मुदा क्रत्वङ्गं क्रतुभिः सर्वैः निवृत्ता किल विग्रहं तेभ्यो विशुद्धविज्ञानं भगवान् व्यतरद्विभुः
येनैवात्मन्यदो विश्वम् आत्मानं विश्वगं विदुः स्वपत्न्यावभृतस्नातो ज्ञातिबन्धुसुहृद्वृतः रेजे स्वज्योत्स्नये वेन्दुः सुवासा सुष्ट्वलङ्कृतः ईदृग्विधान्यसङ्ख्यानि बलस्य बलशालिनः अनन्तस्य प्रमेयस्य मायामर्त्यस्य सन्ति यो नुस्मरेतरामस्य कर्माण्यद्भुतकर्मणः सायं प्रातरनन्तस्य विष्णोः स दयितो भवेत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे बलदेवतीर्थयात्रानिरूपणं नाम एकोनाशीतितमोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिकाजीवनस्मरणं गोविन्दा गोविन्दा प्रेमिकेन्द्र सद्गुरु महाराज की जय।